महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। येन धूता गिरः पुंसां विमलैः शब्दवारिभिः तमश्चाज्ञानजं भिन्नं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। वृत्तौ भाष्ये तथा धातुनाम पारायणादिषु विप्रकीर्णस्य तन्त्रस्य क्रियते सारसङ्ग्रहः। इष्टुपसङ्ख्यानवती शुद्धगणा विवृतगूढसूत्रार्थ व्युत्पन्नरूपसिद्धिः वृत्तिरियं काशिका नाम। व्याकरणस्य शरीरं परिनिष्ठितशास्त्रकृत्यमेतावत् शिष्टः परिकरबन्धः क्रियते यस्य ग्रन्थकारेण। स्थान्यादेश विषये चर्चा चर्चिता वर्तते। यत्र स्थानिवत् आदेशः भवति अनल्विधौ, स्थानिवदादेशो नल्विधौ इति तत्र सूत्रं रचयामास सूत्रकारः। यत्र अनल्विधौ इति विशेषणम्, अनल्विधौ किं भवति? आदेशः स्थानिवत् भवति। यत्र अलाश्रयः विधिर्भवति तत्र तं विधिं वर्जयित्वा अन्यत्र सर्वत्रापि किं भवति? स्थानिधर्माः आदेशेषु अनुवर्तन्ते। एतत् किमर्थं सूत्रकारेण आरचितम् इति चेत् तत्र संरूपं शब्दस्य शब्दसंज्ञा इति शास्त्रं वर्तते अस्मिन् शास्त्रे। अतः धातुसंज्ञा, अङ्गसंज्ञा, पदसंज्ञा, प्रत्ययसंज्ञा इत्यादि सर्वेपि स्थानिधर्माः स्थानिरूपम् आश्रित्य प्रवर्तिताः भवन्ति। यदा स्थानी परिवर्तितं भवति आदेशेन तदा तद्रूपं नास्ति अथवा स्थानिरूपं नास्ति आदेशस्य इति कृत्वा स्थानिगताः ये धर्माः ते आदेशेषु न प्राप्नुवन्ति इति कृत्वा तेषां संक्रमणं स्थानिगतस्य धर्मस्य आदेशेषु संक्रमणं यथा स्यात् इत्येवमर्थम् इदम् अतिदेशसूत्रं सूत्रकारेण आरचितम्। एतत्पर्यन्तम् अस्माभिः पूर्वं दृष्टमासीत् खलु? इदानीं स्थानिना तुल्यं वर्तते इति स्थानिवत्, तत्र तेन तुल्यं क्रिया चेद्वतिः इत्यस्मात् सूत्रात् अत्र वति प्रत्ययः कृतः इति वृत्तिकारः ज्ञापयति। स्थानिना तुल्यं वर्तते। स्थानिना तुल्यं किं? स्थानिना तुल्यं कार्यं प्राप्नोति इति कार्यातिदेशसूत्रमिदं, शास्त्रातिदेशसूत्रं न, अत्र तु कार्यातिदेशसूत्रमिदम् इत्यपि ज्ञापयति वृत्तिकारः। कथं? स्थानिना तुल्यं वर्तते इति स्थानिवत् इत्यत्र तृतीयान्तेन वतिप्रत्ययं शास्ति, तेन तुल्यं क्रिया चेद्वतिः इति सूत्रेण। अत्र क्रियातोल्यं वर्तते। अत्र स्थानिवत् इत्यत्र कः अर्थः? आदेशः स्थानिवत् भवति इत्यस्य कः अर्थः इति चेत् अत्र स्थानिकार्यम् आदेशोऽपि प्राप्नोति। स्थानी यत् कार्यं लभते तत्कार्यम् आदेशोऽपि लभते इति एतत् सूचयितुम् अत्र स्थानिना तुल्यं वर्तते इति स्थानिवत्। स्थानिवत् आदेशः भवति इत्यर्थः अवसीयते। इदानीं स्थान्याश्रयेषु कार्येषु अनलाश्रयेषु स्थान्यलाश्रयाणि कार्याणि वर्जयित्वा किं भवति? आदेशः स्थानिवत् भवति इत्यर्थः। अनल्विधौ इति सूत्रम् इति पदमपि संयोज्य एकवाक्यं करोति वृत्तिकारः। स्थान्याश्रयेषु कार्येषु कीदृशेषु? अनलाश्रयेषु। तत्रापि अनलाश्रयं कुत्र? स्थान्यलाश्रयाणि कार्याणि वर्जयित्वा स्थान्याश्रयेषु कार्येषु कर्तव्येषु आदेशः स्थानिवत् भवति इति सूत्रार्थः। अवगतो वा? स्थान्याश्रयाणि कार्याणि यानि सन्ति तत्रापि स्थान्यलाश्रयाणि इति भवन्ति, तर्हि तानि कार्याणि वर्जयित्वा अन्यानि यानि भवन्ति
तेषु कर्तव्येषु आदेशः स्थानिवत् भवति इति सूत्रार्थः। स्थान्यलाश्रयेषु कार्येषु कीदृशेषु अनलाश्रयेषु तत्र स्थान्यलाश्रयाणि कार्याणि वर्जयित्वा इति अनलाश्रयेषु इत्यस्य अर्थः। आदेशः स्थानिवत् भवति इति। अनल्विधौ अनल्विधिः न अल्विधिः अनल्विधिः, अतः अत्र व्याख्यानम्। अनलाश्रयेषु स्थान्यलाश्रयाणि कार्याणि वर्जयित्वा स्थान्याश्रयेषु कार्येषु कर्तव्येषु आदेशः स्थानिवत् भवति इत्युक्ते तत्र प्रसज्जप्रतिषेधः न अपितु अत्र पर्युदासप्रतिषेधः इति ज्ञापयति वर्तिकारः। अवगतो वा? इदानीं स्थान्याश्रयेषु कार्येषु इति वर्तिकारेण उक्तं। तस्य कः अर्थः? स्थानी आश्रयः येषां येषां स्थानी आश्रयः भवति तेषु कार्येषु। एवं अनलाश्रयेषु अलः आश्रयः येषाम् इति बहुव्रीहि, न अलाश्रयाणि अनलाश्रयाणि इति नै समासः। स्थान्यलाश्रयेषु कार्येषु कर्तव्येषु अनलाश्रयेषु, अनलाश्रयेषु नाम अल् आश्रितः यत्र भवति, यत्र कार्ये अल् आश्रयणम् अस्ति, अलः आश्रयणं भवति तत्र स्थान्यलाश्रयाणि इति। स्थानी चासो अल् इति स्थान्यल्। स्थान्यल् आश्रयः येषां तानि स्थान्याश्रयाणि इति कृत्वा तत्र समासः प्रदर्शितः। आश्रयग्रहणेन अत्र वृत्तिकारः आश्रयशब्दम् उपयुङ्क्ते खलु। सूत्रे आश्रयशब्दस्य प्रयोगः नास्ति। स्थानिवदादेशो नल्विधौ इति सूत्रं, तत्र आश्रयपदस्य उपयोगः नास्ति, परन्तु वृत्तिकारः बहुत्र आश्रयपदम् उपयुङ्क्ते। स्थान्याश्रयेषु कार्येषु अनलाश्रयेषु स्थान्यलाश्रयाणि कार्याणि एवं कृत्वा आश्रयशब्दस्य उपयोगं बहुवारं करोति। अत्र आश्रयग्रहणेन सूत्रे यः अल्विधिशब्दः सः अलाश्रयो विधिः अल्विधिः इति उत्तरपदलोपी समासः इति दर्शयति। अवगतं वा? हरि ओम्। ध्वनि श्रूयते वा? श्रूयते वा? तत्र आश्रयपदस्य उपयोगः एवमर्थं कृतः यतः अत्र योऽयम् अलाश्रयो विधिः अल्विधिः कुत्र अनलाश्रयेषु इति उच्यते खलु। स्थान्याश्रयाणि कार्याणि आदेशेषु भवन्ति, तत्र स्थान्याश्रयाणि कार्याणि कीदृशानि स्युः? अनलाश्रयाणि स्युः इति उच्यते। अत्र अनलाश्रयपदेन किं ज्ञापयति, अत्र किं वा द्योतयति वृत्तिकारः इति चेत् अत्र मध्यमपदलोपी समासः अस्ति इति द्योतयति। अत्र अलाश्रयो विधिः अल्विधिः इति उच्यते, तेन उत्तरपदलोपी समासः अस्ति इति दर्शयति। सः समासः कथं भवति? मयूरविंशकादित्वात् समासं समासस्य अस्माभिः ज्ञानं कर्तव्यम्। अत्र पुनः समासः मयूरविंशकादित्वात् समासः। मयूरविंशकादयश्च इति सूत्रमेकं वर्तते, श्रुतं वा? द्वितीयाध्यायस्य प्रथमपादस्य अन्तिमं सूत्रं मयूरविंशकादयश्च। तस्मात् सूत्रात् अत्र समासः उत्तरपदलोपी समासः अस्ति इति ज्ञातव्यं। तदनन्तरम् अल् आश्रयः विधिः अलाश्रयो विधिः। अल् आश्रयः येषाम् इति अल्विधिः। अल् आश्रयः येषाम् इति अल्विधिः, न अल्विधिः अनल्विधिः। एवं कृत्वा अत्र समासः ज्ञेयः। न अल्विधिः अनल्विधिः इति। कः पुनरलाश्रयो विधिः? अलाश्रयो विधिर्नाम कः इति चेत् यो वर्णमात्राश्रितः भवति। यः विधिः
केवलं वर्णम् आश्रयति स विधिः अल्विधिः इति उच्यते। यस्तु समुदायाश्रितः सः अनल्विधिर्भवति, स अनलाश्रयो भवति। यद्यपि तत्र अवयवत्वेन वर्णाः एव भवन्ति, अलः एव सन्ति, परन्तु समुदायः अल् नास्ति। एवं वा? अत्र कार्येषु इति उच्यते, स्थान्याश्रयेषु कार्येषु इति। तत्र सूत्रे कार्यपदम् अस्ति वा? स्थानिवदादेशो नल् विधौ इति सूत्रं। तत्र कार्यम् इति पदं नास्ति, तत्र विधौ इति वर्तते सप्तम्यन्तं। तस्यैव व्याख्यानं क्रियते स्थान्याश्रयेषु कार्येषु इत्यनेन। विधिशब्दस्य कार्यम् इत्यर्थः। कथं? कार्यशब्देन कर्मसाधनेन विधिशब्दस्य अर्थम् आचक्षाणः किं करोति? विधीयते इति विधिः इति अर्थयति। उदाहरणार्थं कर्मणि अण् किं विधीयते? अत्र अण् प्रत्ययः विधीयते। अतः तत्र अणेव कार्यं खलु, अण् प्रत्यय विधानमेव कार्यम् अस्ति वा? एवं अण् विधीयते इत्यस्य कः अर्थः? अण् कार्यरूपेण अत्र विधीयते इत्यर्थः। अण् विधीयते। अत्र विधिशब्दः कस्मिन् कारके इति चेत् कर्मकारके। विधिशब्दः कर्मकारके, अतः तस्य कः अर्थः भवति? कार्यम् इत्यर्थो भवति। यद् विधीयते तत् विधिः कार्यम्। किं विधीयते अत्र? कर्मणि अण् इत्यत्र अण् विधीयते, अतः अण् कार्यम्। अकस्सवर्णे दीर्घः इत्यत्र किं विधीयते? दीर्घः विधीयते। अत्र दीर्घविधिः, दीर्घकार्यम् इत्यर्थः। एवं च विधिशब्दस्य कार्यम् इत्यर्थः कदा भवति? यदा विधिशब्दे कि इति प्रत्ययः कर्मणि भवति। विधिशब्दस्य निष्पत्तिः कथं भवति? विपूर्वकात् धा इति धातोः कि इति प्रत्ययः भवति। सूत्रम् उपसर्गे घोः सूत्रेण, उपसर्गे घोः किः इति सूत्रेण अत्र कर्मणि कारके किं भवति? कि इति प्रत्ययः भवति। वि उपसर्गपूर्वकस्य धा धातोः किं भवति? कि इति प्रत्ययो भवति। कि प्रत्यये कृते आकारस्य लोपो भवति, विधिः इति रूपं सिद्ध्यति। विधीयते इति विधिः इत्यर्थः तस्य। अवगतं वा? इदानीं तत्र स्थानिवदादेशु अनल् विधौ इति सूत्रमस्ति खलु? तत्र विधौ इति शब्दस्य स्थाने कार्ये इति योजयन्तु। कः अर्थः भवति? स्थानिवदादेशु अनल् कार्येषु, अनल् कार्ये अल् रूपकार्ये अन्यत्र आदेशः स्थानिवद् भवति इत्यर्थः। अल् स्थानिगतः यः अल् तमाश्रित्य कार्ये कर्तव्ये आदेशः स्थानिवत् न भवति, अन्येषु विषयेषु स्थानिवत् भवति इत्यर्थः। अवगतं वा? इदानीं किम् उदाहरणम्? इदं सूत्रं यदर्थम् आरभ्यते तस्य किं प्रयोजनम् इति पृच्छ्यते। किम् उदाहरणम्? धातु अंग कृत तद्धित अव्यय सुप्तिङ् पदादेशाः प्रयोजनम् इति वक्तव्यम्। प्रयोजनम् इति पदस्य अध्याहारः करणीयः।
धातु अंग कृत तद्धित अव्यय सुप् तिङ् पदादेशः प्रयोजनम्। अवगतं वा? पश्यामः, एकैकशः पश्यामः। अत्र धातुः इत्यस्य उदाहरणं पश्यामः। इदानीं धात्वादेशो धातुवत् भवति इत्यर्थः भवति। यदि स्थाने धातुः वर्तते तत् स्थाने आदिष्टोपि धातुवत् भवति, स्थानिवत्। एवं वा? धातुः अपि वर्णाश्रयः अस्ति वा? वर्णसमुदायाश्रयः अस्ति वा? धातुत्वं धातुसंज्ञा कस्य भवति? केवलस्य वर्णस्य भवति वा अथवा वर्णसमुदायस्य भवति? वर्णसमुदायस्य भवति। समुदायस्य धातुसंज्ञा खलु, केवलस्य वर्णस्य न। अतः तत्स्थाने यः आदिष्टः स्थानिवत् इति स्थानिवत् भावं प्राप्नोति। कुतः? अलाश्रयः नास्ति। एवं वा? धातुसंज्ञा अलाश्रितं नास्ति, अलाश्रिता नास्ति। अतः आदेशः धातुस्थाने विधीयमानः आदेशः धातुवत् भवति। उदाहरणम् अस्तेर्भूः भ्रुवो वचिः इति आर्धधातुकविषये प्रागेव आदेशेषु कृतेषु धातोः इति तव्यादयः भवन्ति। तव्य तव्य अनीयर् इत्यादि प्रत्ययाः भूस्थानेरपि भवति, भूधातोरपि भवति। भूधातोः इति न, अस्ते स्थाने यः भू आदेशः भवति तस्मादपि भवति। उदाहरणं भविता भवितुं भवितव्यम्, एवं वक्ता वक्तुं वक्तव्यम्। ब्रू इति धातोः वच् आदेशे कृते वक्ता वक्तुं वक्तव्यम् इति रूपम्। अवगतं वा? एतत् किमर्थम् आरब्धव्यम् इति चेत् अत्र आर्धधातुके विषये अस्तेः भू भवति, ब्रुवः वच् आदेशो भवति। एवमस्ति खलु? आर्धधातुकविषयभूते एव विषयसप्तमी आश्रयिता वर्तते तत्र। अतः आर्धधातुकविषये किं भवति? अस् इत्यस्य भू इति आदेशः भवति। अवगतं वा? इत्युक्ते प्रत्ययोत्पत्तेः प्रागेव तत्र भू इति आदिष्टो भवति, तस्यापि धातुसंज्ञा भवति। कुतः? स्थानिवत् आदेशः इति नियमः। धातुसंज्ञायां सत्यां किं भवति? किमर्थं पृच्छते इति चेत् यदि आर्धधातुके इति परसप्तमी स्यात्, आर्धधातुके इति परसप्तमी स्यात् इत्युक्ते आर्धधातुके परतः अस्ति इति तस्य भू इत्यादेशो भवति इति भवति इति मन्यामहे, तदा क्लेशः एव नास्ति खलु। अस् इत्यस्य धातुसंज्ञा अस्ति इति कारणेन तव्यादयः प्रत्ययाः भवन्ति, तेषु परेषु भू इति आदेशः अनन्तरं भवति इति कृते तदा दोषः अस्ति वा क्लेशः अस्ति वा? धातुसंज्ञा भू इत्यस्य भवतु वा मा वा भवतु, प्रत्ययोत्पत्तिः जाता अस्ति इत्यस्याम् अवस्थायामेव। अस्धातुः तस्य स्थाने तस्मादनन्तरं तव्यादयः प्रत्ययाः भवन्ति, धातुः इति संज्ञा अस्ति इति कारणेन। आर्धधातुकसंज्ञा तस्य भवति, कस्य? तव्य तव्य अनीयर् इत्यादीनां। तदनन्तरम् आर्धधातुके परे अस्तेः भू इति परसप्तमी यदि भवति तदा क्लेशः नास्ति। कुतः? प्रत्ययाः विहिताः। विहितेषु प्रत्ययेषु धातुसंज्ञा भू इत्यस्य भवतु वा मा वा भवतु, तत्र किमपि प्रयोजनं नास्ति। अतः सूच्यते अत्र आर्धधातुकविषये प्रागेव आदेशेषु प्रत्ययोत्पत्तिः क्रियतां वा आदेशः क्रियतां वा इति शङ्कायाम् इति जिज्ञासायाम् आर्धधातुके इति विषयसप्तमी आश्रयणात् अत्र प्रत्ययोत्पत्तेः प्रागेव अत्र आदेशः भवति। आदेशे कृते धातुसंज्ञा अस्ति वा नास्ति वा इति जिज्ञासायाम् इदं सूत्रं प्रवृत्तं भवति। स्थानिवदादेशो नल्विधौ इति।
आदेशः स्थानिवत् भवति इति अनेन निर्णीयते। पुनः तव्यादयः प्रत्ययः भवन्ति। धातुत्वं धातुसंज्ञा अस्यापि अस्ति, कस्य? आदिष्टस्य भू इत्यस्य। अतः भू इत्यस्मात् पुनः तव्यादयः प्रत्ययः भवन्ति। भविता भवितुं भवितव्यं, वक्ता वक्तुं वक्तव्यम् इति। अवगतो वा? इदानीम् अङ्गम्। अङ्गस्य स्थाने यः आदेशो भवति सोऽपि अङ्गसंज्ञको भवति आदेशः। तस्य उदाहरणम् अङ्गादेशो अङ्गवद्भवति केन काभ्यां कैः इति उदाहरणानि। अत्र किम् इत्यस्य किं भवति? विभक्तौ परतः क इति आदेशो भवति। केन सूत्रं किम्? किम् इत्यस्य क इति आदेशः कस्मात् सूत्रात् भवति? विभक्तौ परतः किम् इत्यस्य क आदेशो भवति। इदानीं किम् इति अङ्गसंज्ञा, किम् इत्यस्य अङ्गसंज्ञा विभक्तौ परतः अङ्गसंज्ञा किम् इत्यस्य अस्ति, अस्ति वा? तस्य किम् इत्यस्य अङ्गसंज्ञा अस्ति, तत्स्थाने क इति आदेशः जातः। यस्मात् प्रत्ययविधिस्तदादि प्रत्ययेऽङ्गम् इति सूत्रेण अङ्गसंज्ञा पूर्वस्य आसीत्, किं रूपस्य आसीत्। इदानीं क इति आदेशे जाते अस्य क इत्यस्य अङ्गसंज्ञा न प्राप्नोति स्म स्वं रूपम् इति न्यायात्। यदि अङ्गसंज्ञा न भवति तदा कः दोषः? अङ्गस्य अथवा अङ्गाद् विधीयमानं कार्यं न प्राप्नोति। यदि अङ्गसंज्ञा नास्ति क इत्यस्य तदा टा इत्यस्य इनादेशः भवति वा? न भवति, न स्यात् खलु। यदि क इत्यस्य अङ्गसंज्ञा नास्ति तदा दानहीनसामिनात् स्याः इति तत् प्रवर्तनं न स्यात्। ता इत्यस्य इनादेशः न प्राप्नोति। अतः क इत्यस्यापि अङ्गसंज्ञा प्रार्थ्यते, तद्भवति केन। काभ्याम् इत्यत्र अङ्गसंज्ञा यदि नास्ति क इत्यस्य तर्हि सुपिच इति दीर्घोऽपि न भवति। तस्य अङ्गस्य दीर्घो भवति इति उच्यते। दीर्घः न प्राप्नोति। एवमेव कैः इत्यत्र अतो भिस ऐस् इति उच्यते। अकारान्ताद् अङ्गाद् उत्तरस्य भिसः ऐस् भवति इति उच्यते। क इत्यस्य अङ्गसंज्ञा न स्यात् तर्हि भिसः ऐस्तुं न स्यात्। अतः अङ्गादेशः अङ्गवद् भवति इत्यनेन किं भवति? यत्र केन इत्यत्र इनादेशः, काभ्याम् इत्यत्र दीर्घः, कैः इत्यत्र ऐस् भावः। अवगतं वा? अवगतं वा? अवगतम्। किमः कः इति कादेशे कृते अङ्गाशय इन दीर्घत्व ऐस् भावाः भवन्ति। एवं वा? अस्तु। अङ्ग अनन्तरं कृत्। कृदादेशः कृद्वद् भवति। कृदादेशः कृद्वद् भवति। कृत् नाम प्रत्ययः खलु? प्रत्ययः। तत्स्थाने यः आदेशो भवति सोऽपि कृत्वद् भवति। उदाहरणं पश्यामः। प्रकृत्य, प्रहृत्य इति उदाहरणानि। उदाहरणे प्रकृत्य इत्यत्र किं भवति? प्र उपसर्गपूर्वकस्य कृ इति धातोः पूर्वं कः प्रत्ययः आगतः?
त्वा प्रत्ययस्य किं भवति? समासे ल्यप् भवति। ल्यप् ल्यबादेशो भवति समासे अनै पूर्वे समासे नै ओ पूर्वे ल्यप्। त्वा ल्यप्। इदानीं ल्यप् इत्यस्य यदि संज्ञा नास्ति तर्हि किं किं न भवति? ह्रस्वस्य पिति कृति तुक् अनेन सूत्रेण तुगागमः न प्राप्नोति। तुगागमः न भवति। इदमेकं प्रयोजनं। तुगागमः न प्राप्नोति। त्वा प्रत्ययः कृत् आसीत्, तत्स्थाने विधीयमानः ल्यप् इति आदेशः सः कृत् न स्यात् स्वरूपमिति न्यायेन, अतः अतिदिश्यते, स्थानेव आदेशो भवति इति। एवं वा? यदि यकारः कृत्संज्ञकः, यदा यकारः कृत्संज्ञको भवति तदा तुक् इति आगमः भवति। तुक् इति आगमः भवति। त्वो ल्यवादेशे कृते ह्रस्वस्य पिति कृति तुक् इति तुगागमः भवति। इदं प्रयोजनं कृत्संज्ञकस्य, कृत्संज्ञायाः प्रयोजनं। कृदादेशः कृद्वद् भवति इत्यनेन प्रकृत्य प्रहृत्य इत्यादिषु तकारस्य श्रवणं भवति, नो चेत् प्रक्रिया प्रह्रिया इत्येवं स्यात्। अवगतं वा? अवगतम्। तदनन्तरं तद्धितम्। तद्धितस्य स्थाने यः आदेशः भवति सोऽपि तद्धितवत् भवति। तद्धितादेशः तद्धितवत् भवति। प्रयोजनं दाधिकम् अद्यतनम् इति उदाहरणम्। अत्र किं भवति? कृत्तद्धितसमासाश्च इति प्रातिपदिकसंज्ञा भवति। दाधिकम् इत्यत्र किम् अस्ति? प्रत्ययः कः? दाधिकम् दध्नष्ठक् इति एकः प्रत्ययः वर्तते, एकं सूत्रं वर्तते। दधि शब्दात् ठक् इति प्रत्ययः भवति, तस्य विकारः इत्यस्मिन् अर्थे। दाधिकम्, दाधिकं किं भवति? दध्नो विकारः दाधिकम्। किं भवति दाधिकम्? श्रीखण्ड, श्रीखण्ड, तक्रं सर्वं दाधिकं, दाधिकम्। अत्र प्रत्ययः कः? ठक् इति प्रत्ययः। दधि प्लस् ठक् इति स्थितिः। तस्य स्थाने ठकारस्य किं भवति? ठस्य इकः इति सूत्रम्। ठस्य एकः इति इकादेशो भवति ठकारस्य। रूपमिदानीं दाधिकम् इति रूपम्। दधि इति इकारस्य लोपो भवति, इकादेशः अथवा न, क्षम्यताम्, इसुसुप्तान्तात् कः इति। ठस्येकः इत्येव। ठस्येकः इति इकारादेशे कृते दधि इकारस्य लोपो भवति, दाधिकम् इति रूपं भवति, आदेः वृद्धिर्भवति, दाधिकम् इति। इदानीं ठ इत्यस्य तद्धितसंज्ञा आसीत्, तस्य स्थाने ठस्येकः इति यदा इकारादेशो इक इति आदेशो भवति तदा तस्यापि तद्धितसंज्ञा इष्यते, स्वं रूपमिति न्यायात् न प्राप्नोति स्म। अतः तस्यापि तद्धितसंज्ञा भवति। तद्धितस्य स्थाने विधीयमानः आदेशः सोऽपि तद्धितवत् भवति। तद्धितसंज्ञायां किं सति? तद्धितसंज्ञायां किं भवति? कृत्तद्धितसमासाश्च इति प्रातिपदिकसंज्ञा सिद्ध्यति, दाधिकम्। अवगतं वा? अद्यतनम्, अद्यतनं कथं भवति? अद्यतनं कथं सिद्ध्यति? स्मर्यते वा?
सायञ्चिरं प्राह्णे प्रगे अव्ययेभ्यः टुट्यलौ टुट् च इति एकं सूत्रं वर्तते। सायन्तनं चिरन्तनं श्रुतं वा? सायन्तनं चिरन्तनम् इति न श्रुतं वा? सायं सायन्तनं चिरन्तनं अद्यतनम्। अत्र अद्य इति अव्ययं खलु? अद्य इति अव्ययं। तस्मात् अव्ययात् ट्यू अन्यत् ट्युल् इति द्वौ प्रत्ययो भवतः टुट् च आगमो भवति। अद्य शब्दात् ट्यू इति प्रत्ययः अथवा ट्युल् इति प्रत्ययः ट्युट्युलौ इति प्रत्ययः। तत्र ट्यू प्रत्ययस्य किम् अवशिष्यते? ट्यू इति अवशिष्यते, एवं वा? तस्य अनन्तरं टुट् इति आगमः। तस्य आगमः यू प्रत्ययस्य कुत्र भवति? आदौ भवति। अद्य यु इत्यनयोर्मध्ये टुट् इति आगमः। अद्य तु यु यु इत्यस्य किं भवति आदेशः? युवोः अनाको अनादेशो भवति। यु इत्यस्य अनादेशो भवति, एवं वा? अद्य तु अन् अद्यतन इति एवम्। अवगतं वा? अद्य प्लस टुट् आगमः, तदनन्तरं ट्यू इति प्रत्ययः। ट्यू इत्यस्य टकारः इत्संज्ञको भवति, अनुबन्धलोपे जाते यु इति अवशिष्यते। तस्य यु इत्यस्य युवोरनाको इति अनादेशो भवति। इदानीं यु इति तद्धितसंज्ञकः, तत्स्थाने आदेशः सोऽपि तद्धितवत् भवति। तेन अद्यतनम् इत्यत्र प्रातिपदिकसंज्ञा सिद्ध्यति। अवगतं वा? युवोरनाको इत्यनेन सूत्रेण यु इति तद्धितस्य स्थाने अन इति आदेशः भवति, कोऽपि तद्धितवत् भवति। अवगतं वा? कृत्तद्धितसमासाश्च इति प्रातिपदिकसंज्ञा सिद्ध्यति, तद्धितादेशः तद्धितवत् भवति इत्यनेन। तदनन्तरम् अव्ययम्। अव्ययस्य स्थाने यः आदेशो भवति सोऽपि अव्ययवत् भवति। अव्ययादेशो अव्ययवत् भवति। किम् उदाहरणं? प्रस्तुत्य, प्रहृत्य, उपहृत्य, उपस्तुत्य। अत्र किं किं जायते? त्वान्तं तु अव्ययम् आसीत्, समासानन्तरं ल्यप् इति परिवर्तते, ल्यप् अपि अव्ययम् इति अव्ययं भवति। स्तुत्वा इति अव्ययम् आसीत्, स्तुत्वा इति अव्ययम् आसीत्, समासे कृते प्रस्तुत्य इति अव्ययस्य स्थाने समुदायस्य एव आदेशो भवति। सोऽपि अव्ययसंज्ञको भवति। अव्ययादाप्सुपः इति सुब्लुग् भवति। अव्ययस्य स्थाने विधीयमानः आदेशः सोऽपि अव्ययवत् भवति। अव्ययत्वं कथमासीत्? त्वातोसुनकसुनः इत्यनेन त्वातोसुनकसुनः इति अव्ययसंज्ञा आसीत्। तत्स्थाने विधीयमानः ल्यवादेशः सोऽपि अव्ययवत् भवति। अव्ययादाप्सुपः इति सुब्लुग् भवति। अवगतं वा? प्रस्तुत्य, प्रहृत्य, उपस्तुत्य। अत्र तदेव समानकर्तृकयोः पूर्वकाले दिक्त्वा प्रत्ययः, समासेनै पूर्वे क्त्वोल्यप् इत्यनेन क्त्वा प्रत्ययस्य लभादेशः, स्थानिवद्भावेन अस्य तदन्तस्य अव्ययसंज्ञा भवति। प्रस्तुत्य सु इति स्थिते किं भवति? अव्ययादाप्सुपः इत्यनेन अव्ययसंज्ञकत्वात् विहितस्य सुप्रत्ययस्य लुग् भवति। एवं प्रस्तुत्य। इदानीं सुबादेशः सुब्वत्। सुबादेशः सुब्वत् भवति। उदाहरणं किं? वृक्षाय, प्लक्षाय।
अत्र सुप् किमासीत् ङे ङेर्यः ङे इति सुप् आसीत् तत्स्थाने यकारादेशः सोऽपि सुब्वद् भवति तेन किं भवति अतो दीर्घो ययादौ दीर्घो ययि दीर्घः भवति खलु ययादौ सुपि परे दीर्घो भवति इति उच्यते यदि यकारः सुपेव न स्यात् तर्हि दीर्घो ययि अतो दीर्घो ययि सूत्रस्य अतो दीर्घो ययि सुपि च क्षम्यताम् अतो दीर्घो ययि इति न सुपि च इति सुपि च परे किं भवति अकारान्तस्य अङ्गस्य ययादौ सुपि परे दीर्घो भवति इति दीर्घत्वं भवति इदानीं नो चेत् दीर्घादेशः न स्यात् वृक्षाय लक्षाय इति एवं सुप् तिङ् तिङादेशः तिङ्वत् तिङादेशः तिङ्वत् भवति किम् उदाहरणम् अकुरुताम् अकुरुतम् तत्र सुप्तिङन्तं पदम् इति पदसंज्ञा भवति अत्र कः आदेशः अत्र कः लकारः आदौ अकुरुताम् अकुरुतम् कोऽयं लकारः धातुः कः लोट् लकार लोट् लकारे लोट् लकारे अडागमः अस्ति इति चेत् तत्र कोऽपि ङिद्लकारः इति खलु अडागमः अस्ति अतः ङिद्लकारः अत्र उकारस्य श्रवणं भवति अतः सार्वधातुकलकारः एवं वा ङित्लकारेषु सार्वधातुकलकाराणि कति सन्ति लङ् इति लकारः विधिलिङ् इति सार्वधातुकलकारः अन्यत् सर्वम् आर्धधातुकलकाराणि खलु अन्यानि सर्वाण्यपि आर्धधातुकलकाराणि अत्र विधिलिङ् अस्ति वा इदं विधिलिङ् नास्ति कुतः अडागमः श्रूयते इति कारणेन अडागमः अस्ति विकरणः तावत् उभयत्र सिद्ध्यति लङ्लकारेपि अस्ति विधिलिङ्लकारेपि विकरणस्य उकारस्य श्रवणं भवति परन्तु अत्र यद् उदाहरणरूपेण प्रदर्श्यते तत् विधिलिङ्लकारः नास्ति कुतः अडागमस्य श्रवणात् अतः अयं लङ्लकारः लङ्लकारे ङित्लकारेषु तस् थस् तस् तस् थ मिपां तां तामः इति अनेन अत्र तामादेशः भवति कस्य स्थाने तामादेशः तस् इति प्रथमपुरुषस्य द्विवचनस्य स्थाने तस् इत्यस्य ताम् इति आदेशः भवति इदानीं तस् इति प्रत्ययः किमासीत् तिङ् आसीत् खलु तत्स्थाने विधीयमानः आदेशः तां सुपि तिङ् एव भवति तेन तिङादेशः तिङ्वद् भवति तेन किं साधितम् इति चेत् सुप्तिङन्तं पदम् इति पदसंज्ञा सिद्धा भवति पदसंज्ञायां सत्यां किं भवति मकारस्य लोपो न भवति अस्ति वा एवम् एवमस्ति वा न न मया एवमेव विनोदः कृतः अत्र मकारस्य किं न भवति न विभक्तौ तुस्माः इति तस्य लोपः विभक्तिसंज्ञा अस्ति इति तत् स्मरणीयमासीत् अत्र तस् इत्यस्य किमस्ति विभक्तिसंज्ञा अपि अस्ति खलु तस् इत्यस्य विभक्तिसंज्ञा अस्ति तत्स्थाने विधीयमानः तामादेशोऽपि विभक्तिसंज्ञको भवति अतः न विभक्तौ तुस्माः इति मकारलोपो न भवति तिङादेशः तिङ्वद् भवति तेन किं किं सिद्ध्यति विभक्तिसंज्ञा च सिद्ध्यति तिङादेशः तिङ्वत् तिङ् यतः विभक्तिसंज्ञकः अतः तत्स्थाने आदिष्टः
तां सोऽपि विभक्तिसंज्ञकः अतः मकारस्य लोपो न भवति इति एकम्। अन्य तिङादेशः तिङ्वद् भवति इत्यनेन पदसंज्ञा च सिद्ध्यति। एवं वा? सुप्तिङन्तं पदम् इति पदसंज्ञा सिद्ध्यति, द्वयं सिद्ध्यति। अवगतं वा? अस्तु, अग्रे पदादेशः पदवद् भवति। पदं पदादेशः पदवद् भवति। उदाहरणार्थं ग्रामो स्वं जनपदो न स्वं, वः नः इति प्रयोगः। तदस्माकम् उदाहरणद्वयं। वः इति एकम् उदाहरणं, नः इति उदाहरणम्। अत्र किं भवति? पदस्य इति ऋत्वं भवति। अत्र पदं किमस्ति? सुप्तिङन्तं पदं, सुबन्तं तिङन्तं च पदसंज्ञं भवति खलु? एवं वा? इदानीं युष्माकम् इत्यस्मिन् अर्थे वः, अस्माकम् इत्यस्मिन् अर्थे नः अस्ति वा? एवं तत्र वः शब्दस्य प्रातिपदिकं किम्? युष्मत् इति प्रातिपदिकं। तस्य षष्ठी विभक्तौ बहुवचने वः इति आदेशः। एवमेव अस्मत् शब्दस्य षष्ठी विभक्त्यन्तस्य बहुवचनस्य किं भवति? नः इति आदेशो भवति। कथं भवति एवं? बहुवचनस्य वस्नसौ इति सूत्रमेकं वर्तते, अष्टाध्यायी वर्तते खलु? कृपया तत्र अष्टमाध्यायस्य पादस्य इदं सूत्रं बहुवचनस्य वस्नसौ तत् सूत्रं पश्यन्तु एकवारम्। अष्टमाध्यायस्य प्रथमपादस्य इदं सूत्रं बहुवचनस्य वस्नसौ, 21तमं सूत्रं। लब्धं वा? तत्र सूत्रमेकम् अनुवर्तते। किं? युष्मदस्मदोः षष्ठी चतुर्थी द्वितीयास्थयोः इति अनुवर्तते। युष्मत् अस्मत् इत्यनयोः शब्दयोः कीदृशयोः? षष्ठी चतुर्थी द्वितीयास्थयोः। षष्ठ्यन्तं वा द्वितीयान्तं वा चतुर्थ्यन्तं वा स्यात्। युष्मदस्मत् शब्दान्तं, युष्मदस्मत् शब्दौ तावत् षष्ठ्यन्तं द्वितीयान्तम् अथवा चतुर्थ्यन्तं। तत्र यदि बहुवचनान्तम् अस्ति तर्हि तस्य युष्मशब्दस्य षष्ठी बहुवचनान्तस्य किं भवति? वस् इति आदेशो भवति। अस्मत् शब्दस्य बहुवचनान्त षष्ठी बहुवचनान्तस्य किं भवति? नस् इति आदेशो भवति। अवगतं वा? इदानीं युष्माकम् इति वस्, अस्माकम् इति नस्। अवगतं वा? बहुवचनस्य वस्नसौ इति षष्ठ्यन्तस्य बहुवचनान्तस्य युष्मदः अस्मदश्च किं भवति? वस्नसौ आदेशौ भवतः। इदानीम् आदेशः स्थानिवत् स्यादिति वः नः इत्येतयोः पदसंज्ञा भवति। पदसंज्ञायां सत्यां किं भवति? सकारान्तं पदं वस्, सकारान्तं पदं नस् इति कृत्वा तस्य ससजशोरुः इति ऋत्वं विसर्गश्च भवति। अवगतं वा? यदि पदसंज्ञा न स्यात्, आदेशः स्थानिवत् इति सूत्रं नास्ति, तदा वस् इत्येव श्रूयते, वः नः इति न भवति, ऋत्वविसर्गौ न भवतः। अवगतं वा? ध्वनि श्रूयते वा सम्यक् सर्वेभ्यः?
न श्रूयते वा सम्यक्? हाँ, मुझे थोड़ा ये आ रहा है, आपके ध्वनि में डिस्टरबेंस हो रहा है मेरे। एवं वा? बाकी लोगों को सुनाई दे रहा है क्या? अवरुद्धा अस्ति वा वाणी मम? न, इदानीं तु सम्यक् अस्ति महोदय। इदानीं सम्यक् अस्ति वा? आम् आम्, इदानीं सम्यक् अस्ति। अस्तु, किञ्चित् उच्चैः वदामि तर्हि। हा, इदानीं सम्यक् अस्ति। आदेशः स्थानिवत् स्यादिति किं भवति? पदादेशः पदवत् भवति। पदस्य स्थाने विधीयमानः आदेशः पस् इति नस् इति एतौ किं भवतः? पदसंज्ञको भवतः। तेन ससजुषोरुः इति सकारान्तस्य पदस्य विधीयमानं ऋत्वं सिद्ध्यति। ससजुषोरुः वः नः इति सिद्ध्यति। अवगतं वा? अथ दलकृत्यानि। इदानीम् इदम् उदाहरणं तु दृष्टम् अस्माभिः। किं किं? धातुवत्, धातु, पदवत्, अङ्गं, कृत्, अव्यय, पद इत्यादीनि तत्र एतेषु स्थाने विधीयमानः आदेशः स्थानिवत् भवति इति दृष्टम्। इदानीं यदि अस्मिन् सूत्रे यदि अस्मिन् सूत्रे वत्करणस्य उपरि आक्षेपः क्रियते। बहुत्र अतिदेशसूत्रं कथमस्ति? अतिदेशसूत्रस्य निर्णयः कथं जायते इति चेत् यत्र यत्र वत् इति पदं भवति, वत् इति पदं श्रूयते, वत् प्रत्ययान्तं श्रूयते, तत्र अतिदेशसूत्रं तत् इति निर्णीयते खलु? आद्यन्तवत् एकस्मिन् आदिवत् अन्तवच्च कार्यं भवति। आद्यन्तवत् अन्तादिवच्च असिद्धवत् अत्राभात्। एवं यत्र यत्र वत्करणं भवति तत्र सर्वत्र अस्माभिः किम् अङ्गीक्रियते? तत् सूत्रम् अतिदेशसूत्रम् इति अङ्गीक्रियते खलु? परं सर्वत्र तथा न करोति सूत्रकारः। यत्र यत्र अतिदेशः इष्यते तत्र सर्वत्र वत् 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 इति वतिप्रत्ययान्तं न योजयति, वतिप्रत्ययं न योजयति। उदाहरणार्थं तिंशित् सार्वधातुकम् अपित् असंयोगात् लिट्कित् इत्यादिषु असंयोगात् लिट् कित्वत् इति अस्ति वा? केवलं कित् इति अस्ति वा? कित् इत्येव अस्ति। तत्र वत् इति नास्ति, किद्वत् इति तु अर्थः, परन्तु कित् इत्येव सूत्रम्। सर्वत्र वतिप्रत्ययस्य अपेक्षा नास्ति। एवम् अस्ति वा? सूत्रकारः क्वचित् वतिप्रत्ययं शास्ति, क्वचित् वतिप्रत्ययं न शास्ति। विनापि वतिं तत्र अतिदेशसूत्रं दर्शयति क्वचित्। अतिदेशसूत्रमिदमस्ति असंयोगः लिट्कित् सार्वधातुकम् अपित् इत्यादिषु विना तत्र वतिप्रत्ययं तत्र अतिदेशसूत्रमिदम् इति अतिदेशसूत्रं शास्त्रे। एवम् अत्रापि स्थानिवत् इति किमर्थं? स्थान्यादेशौ, स्थानी आदेशः अनल्विधौ इति सूत्रं करोतु। किमर्थं वत्प्रत्ययस्य उपयोगः? अवगतं वा? तस्य विषये अत्र चर्चा क्रियते। अथ वत्करणं किमर्थम्? स्थानी आदेशस्य संज्ञामाविज्ञायी इति करोति, तस्य समाधानं क्रियते। स्थानी आदेशः अनल्विधौ इति सूत्रं स्यात्। स्थानी आदेशः अनल्विधौ, स्थानिवत् आदेशः इति अस्ति, वत्प्रत्ययाभावे स्थानी आदेशः अनल्विधौ इति सूत्रं स्यात्। तदा संज्ञाप्रकरणमस्ति खलु इदम्। अस्मिन् प्रकरणे, अस्मिन् पादे
बहूनि सूत्राणि तावत् संज्ञासूत्राणि, क्वचित् अन्यान्यपि सन्ति। तत्र प्राधान्यं कस्य अस्ति इति चेत् संज्ञासूत्राणां प्राधान्यम् अस्ति वा? मल्लग्रामवत् इदं प्रकरणं संज्ञाप्रकरणम् इति उच्यते। मल्लग्रामवत् अयं दृष्टान्तः परिचितोऽस्ति वा? न परिचितः। हाँ, मल्लाः सन्ति। मल्लाः इत्युक्ते रेस्लर्स्। ते आधिक्येन एकस्मिन् ग्रामे सन्ति। अन्येपि जनाः सन्ति, कृषिकाः सन्ति, व्यापारिणः सन्ति, अन्येपि सन्ति, परन्तु तत्र प्राधान्येन मल्लाः सन्ति अधिकाः। तस्य ग्रामस्य नाम मल्लग्रामः इति उच्यते। मल्लानां ग्रामः मल्लग्रामः इति मल्लग्रामस्य व्यवहारः। परन्तु तत्र केवलाः मल्लाः एव सन्ति वा? न सन्ति। तथापि अन्येषु सत्स्वपि तत्र मल्लानाम् आधिक्यं वर्तते, मल्लानां प्राधान्यं वर्तते इति कारणेन संज्ञा तावत् ग्रामस्य मल्लग्रामः इति भवति व्यवहारः। एवम् अस्मिन् पादे बहूनि सूत्राणि संज्ञासूत्राणि अस्ति वा? आधिक्येन आधिक्येन संज्ञासूत्राणि सन्ति इति कारणेन इदमपि सूत्रं संज्ञासूत्रम् इति भ्राम्येत कश्चित्, इति भ्रमः आयाति। आदेशः स्थानी आदेशः अनल्विधौ इति सूत्रं यदि भवति तदा स्थानी इत्यत्र एकवचनान्तं दृष्ट्वा आदेश इत्यत्रापि एकवचनं दृष्ट्वा तत्र ओहो इदं सूत्रं संज्ञासंज्ञसूत्रं, संज्ञासंज्ञभावं संज्ञासंज्ञसम्बन्धं द्योतयति इति कश्चित् छात्रः भ्राम्येत। यतः अस्मिन् प्रकरणे अस्मिन् पादे बहूनि सूत्राणि संज्ञासूत्राणि सन्ति। अत्र यदि एकवचनान्तं प्रथमाविभक्त्यन्तं भवति तत् संज्ञासूत्रेण बहुत्र श्रूयते। अतः अत्र यदि स्थानी आदेशः इति पदद्वयं शृणोति, ओहो स्थानी आदेशः प्रथमाविभक्त्यन्तं वर्तते, अतः इदं संज्ञासूत्रं स्यात् इति कश्चित् भ्राम्येत। तथा विज्ञानं न स्यात् अस्य सूत्रस्य इति एतदर्थम् अत्र वत्करणं स्पष्टार्थं करोति। स्पष्टता यथा स्यात्। स्थानी आदेशस्य संज्ञा मा विज्ञायि इति सूत्रकारः वत्करणं शास्ति। अन्यत् स्वाश्रयम् अपि यथा स्यात् इत्येवमर्थम्। स्वाश्रयं कार्यमपि यथा स्यात्। तत् कथम् इति पश्यामः। स्वाश्रयम् अपि इत्यनेन वर्तिकारस्य कः अभिप्रायः इति पश्यामः अग्रे। आदौ तावत् अथ वत्करणं किमर्थम् इत्यस्य उपरि किञ्चित् प्रकाशं कुर्मः। अत्र असंयोगाल्लिट्कित् इत्यादिषु यथा विनापि वत्करणम् अतिदेशः सिद्ध्यति तद्वत् अत्रापि सिद्ध्यति इति प्रश्नः। प्रश्नस्य आशयः अयं, किमर्थं वत्करणम् इत्यस्य। तस्य समाधानं किम् उक्तम्? स्थानी आदेश संज्ञाविज्ञायि इति समाधानम् उक्तम्। अथ वत्करणं किमर्थम् इत्यस्य आक्षेपस्य कः अभिप्रायः आसीत्? विनापि वत्करणम् अतिदेशः सिद्ध्यति इति आसीत्। तस्य समाधानं किमुक्तं? वत्करणम् अत्र एतदर्थम् उपयुज्यते यतः स्थानी आदेशस्य संज्ञामाविज्ञायि इत्येवमर्थम् अत्र वत्करणं कृतम् इति समाधीयते। अस्य समाधानस्य कः आशयः? प्रायेण हि अस्मिन् पादे वृद्धिरादि इत्यादीनि सूत्राणि संज्ञासंज्ञसम्बन्धार्थानि एव दृष्टानि। एवं वा? मल्लग्रामवत् इदमपि सूत्रं संज्ञासूत्रम् इति कृत्वा भ्राम्यते। अतः असति वत्करणे स्थान्यादेशस्य संज्ञा विधीयते इति विज्ञायते। आदेशः एकः भवति, तस्य स्थानी इति संज्ञा स्यात्। असति हि वत्करणे स्थानी आदेशस्य संज्ञा विधीयते इति विज्ञायेत। अवगतं वा? स्थानी एकः वर्तते, तस्य स्थाने आदेशो भवति।
आदेशे कृते तस्य आदेशस्य स्थानी इति एका संज्ञा। यथा आकारः विधीयते, आकारस्य वृद्धिः इति संज्ञा। एवं वा? एवं आदेशस्य स्थानी इति संज्ञा मा स्यात्। स्थानी इति संज्ञासूत्रं नास्ति, इदं तु स्थानिवत् इति अदिदेशसूत्रमिदम् इति वत्करणेन तत् इतोपि स्पष्टीकरोति सूत्रकारः। वत्करणम् एवमर्थं कृतम् इति। अवगतं वा? तदेवं मा विज्ञायि इत्येवमर्थं वत्करणं कृतम्। स्थानी आदेशस्य संज्ञा मा विज्ञायि। अवगतं वा? आदेशस्य स्थानी इति संज्ञा मा विज्ञायि इत्येवमर्थम् इदं कृतं वत्करणम्। अथ किमर्थं स्थानी आदेशसंज्ञा नेष्यते? इदानीं तस्य उपरि आक्षेपः क्रियते। भवतु, स्थानी इति संज्ञा यदि भवति तर्हि कः दोषः? इत्युक्ते स्थानी अकारः, तस्य स्थाने विधीयते आ इति दीर्घः आदेशः, एवं मन्यामहे। भवतु वा? अ इति स्थानी, तस्य स्थाने आ इति दीर्घः आदेशो भवति। इदानीम् आ इति दीर्घस्य स्थानी इति संज्ञा, केवलं स्थानी इति सकारादिरूप आदेशः संज्ञा नास्ति, तत् परन्तु स्थानिनः ये याः संज्ञाः सन्ति ते अत्र आदिष्टाः भवन्ति, अथवा ताः अत्र आदिष्टाः भवन्ति इति मन्यामहे। किं नेष्यते वा? एवं कृतेपि सिद्ध्यति खलु। अ इति ह्रस्वस्य अकारस्य यदि प्रत्ययः इति संज्ञा अस्ति, तत्स्थाने विधीयते आ इति आदेशः, सः अपि स्थानिसंज्ञां लभते। यद्धर्मयुक्तः स्थानी तत्संज्ञकः आदेशोऽपि, अथवा यत्संज्ञकः स्थानी तत्संज्ञकः आदेशोऽपि इति आदेशः स्थानी इति आदेशस्य स्थानी इति संज्ञा यदा भवति तर्हि किमर्थं नेष्यते? तेनापि सिद्ध्यति खलु इति प्रश्नः। अतः उत्तरम् उक्तं स्वाश्रयम् अपि यथा स्यात् इति। स्वाश्रयमपि यथा स्यात् इत्यस्य कः अभिप्रायः इति चेत् अत्र अस्माभिः किं किं दृष्टं? संज्ञासंज्ञप्रकरणं दृष्टं खलु। वृद्धिरादेः च अदेङ्गुणः इत्यादि प्रकरणे अस्माभिः किं किं दृष्टं? संज्ञा एका वर्तते वृद्धिः इति, तस्य स्थाने सा संज्ञा, संज्ञिनः के? आदैचः। तत्र यत्र यत्र संज्ञा अस्ति तत्र तत्र संज्ञा संज्ञिनं प्रत्याययति, एवं वा? उदाहरणार्थं वृद्धिरेचि इति सूत्रम्। अवर्णाद् एचि परे पूर्वप्रयोगस्थाने वृद्धिरादेशो इत्युक्ते वकार ऋकार धकारादि भवति वा तत्र? न। अपि तु संज्ञा शब्देन संज्ञापदं संज्ञिनं प्रत्यायते। अत्र आकार एकार औकारं प्रस्तौति, एवं वा? उपस्थापयति। संज्ञा संज्ञिनं प्रत्याय किं भवति? स्वयं कार्यं तत्र न प्रतिपद्यते। संज्ञा हि संज्ञप्रत्ययनार्था अस्ति वा? संज्ञनं बोधयति, न तु संज्ञा स्वयं कार्यं प्राप्नोति। न स्वयं कार्यं प्रतिपद्यते, अपि तु तत् प्रत्यायितः संज्ञी कार्यं प्राप्नोति, एवं वा? एवम् अत्रापि अत्र यदि स्थानी आदेशस्य संज्ञा स्यात्, स्थानी आदेशस्य संज्ञा इति भवति, तदा आदेशस्यैव हि संज्ञिनः कार्यं स्यात्, न तु संज्ञाभूतस्य स्थानिनः। अवगतं वा? पुनरेकवारं वदतु महोदय। यदि अत्र स्थानी आदेशस्य संज्ञा इति मन्यामहे तदा किं भवति? स्थानिवदादेशो अनल्विधौ इति सूत्रम्। इति सूत्रं, तत्र संज्ञासंज्ञसूत्रमिदम् इति मन्यामहे। अतिदेशसूत्रं न, इदं संज्ञासूत्रं। तदा किं भवति? आदेशः स्थानी इति संज्ञां लभते।
स्थानी स्थानी इति संज्ञा कस्य अस्ति इदानीम् आदेशस्य अस्ति। आम् स्थानिनः उच्यमानं कार्यं कुत्र भवति? आदेशस्य भवति। आदेशे आदेशस्य भवति। स्थानिनः किमपि कार्यं न भवति। एवं वा? आम् आम् संज्ञा एवं वा? एतत्तु संज्ञा। एवमस्ति वा? आम् आम् वृद्धिः इति पदेन आकार इकार उकाराणां विधानं भवति। वृद्धि इति शब्दस्य किमपि व्यत्यासः न भवति। नास्ति। आम् एवमस्ति वा स्थितिः? आम् महोदय आम्। अत्र पश्यामः। उदाहरणमेकं दर्शयति वृत्तिकारः। आवधिष्ट इति एकम् उदाहरणम्। आवधिष्ट इत्यत्र किमस्ति? आङ्पूर्वकस्य हन् इति धातोः लुङ्लकारः। आङ्पूर्वक हन् धातोः लुङ्लकारः। इदानीम् अस्य किं भवति? लुङ्लकारस्य स्थाने आत्मनेपदं वा भवति परस्मैपदं वा भवति? किं वा स्यात् अत्र? हन् धातुः कीदृशः? परस्मैपदी वा आत्मनेपदी वा? उभयपदी नास्ति, आत्मनेपदी। हणोवद लुंगी तेन आत्मनेपदम्। हण् धातु परस्मैपदी धातु अस्ति, बट हणोवद लुंगी अनेन सूत्रेण वधादेशः क्रियते। अत्र पश्यामः। आङ्पूर्वकस्य हनधातोः लुङ्लकारः, परन्तु सः अयं हन् धातुः परस्मैपदी वर्तते। हन्ति, हतः, घ्नन्ति इति रूपम्। आदादिकः अयं हन् धातुः परस्मैपदी वर्तते। अस्मात् आङो यमहनः इति एकं सूत्रं वर्तते। आङो यमहनः इति एकं सूत्रं। किं वदति इदं सूत्रम्? आङ् उपसर्गविशिष्टस्य यमधातोः हनधातोश्च किं भवति? आत्मनेपदं भवति, तङ् भवति। आ यम् आत्मनेपदम्, आ हन् आत्मनेपदम्। एवम् आङो यमहनः यमधातोः आत्मनेपदं भवति कदा? आङ् उपसर्गः यदा उपसृष्टो भवति। एवम् आङो यमहनः हन् धातोश्च आत्मनेपदं भवति आङो यमहनः इति। एवं वा? एवम् आत्मनेपदं प्राप्तम्। इदानीं किं भवति? अस्य आ हन् लृ, क्षम्यताम् अत्र आकारः त्यक्तः। आ हन् लृ इति स्थिते आत्मनेपदेष्वन्यतरस्याम् इति एकं सूत्रं वर्तते। वधादेशः हनो वध लुङि आत्मनेपदेष्वन्यतरस्याम् इति एकं। हनः धातोः हन् इति धातोः वधादेशो भवति लुङ्लकारे, आत्मनेपदेषु अन्यतरस्यां भवति वधादेशः। अवगतं वा? इदानीम् अयम् अत्र आत्मनेपदेषु इत्यत्र सप्तमी विषयसप्तमी। आत्मनेपदेषु इति सप्तमी, परसप्तमी नास्ति, विषयसप्तमी। आत्मनेपदविषये किं भवति? विकल्पेन वधादेशः भवति। तेन किं स्यात्? आ वध त मध्ये सिच् प्रत्ययः। एवं वा? तदनन्तरं किं भवति? इडागमः, वध इत्यत्र दकारस्य अकारलोपः, सिच् इति सकारस्य मूर्धन्यादेशः, ष्टुत्वम्। आ वध इट् स त आवधिष्ट इति रूपम्। अवधिष्ट। अवगतं वा? अकारः कस्मात् सूत्रात् भवति? अकारलोपः, अतोलोपः इति। अतोलोपः इति अकारलोपः। वध इति अकारान्तो आदेशः, अकारान्तः अयम्। अनोवध लुङि इति वधादेशः यः भवति सः अकारसहितः। वध इति नास्ति, वध इत्येव। तस्य धकारोत्तर अकारस्य लोपः भवति। अवगतं वा? अवगतम्। एवं च आवधिष्ट इति रूपम्। अडागमोऽपि मध्ये भवति, सोऽपि अत्र उपसर्गेण आकारेण सह दीर्घादेशं प्राप्नोति। आवधिष्ट इति रूपम्। अत्र वध इति धातोः हन् इति धातोः वधादेशः जायते खलु? अयं वधादेशः किं भवति? आदेशः।
सः स्थानीयसंज्ञको भवति। एवं वा? स्थानीयसंज्ञकः भवति। अतः आत्मनेपदं कस्मात् भवति? नाम स्थानी कः अस्ति? हन् इति अस्ति। एवं वा? स्थानी हन्, तस्य स्थाने वध इति आदेशः। इदानीं यत्र यत्र क्षम्यतां वधादेशः तस्य स्थानी इति संज्ञा भवति। पुनः वदामि। हन् इति धातुः स्थानी, तस्य स्थाने वध इति आदेशः। वधादेशे कृते स्थानी आदेशः अनल् विधौ इति सूत्रम्। स्थानी आदेशः अनल् विधौ संज्ञासूत्रम्। आदेशः स्थानीयसंज्ञको भवति, आदेशस्य स्थानीयसंज्ञा भवति। स्थाने किं रूपमस्ति? हन् रूपमस्ति। तदेव आदेशस्यापि संज्ञा। वध इत्यस्य हन् इति संज्ञा अस्ति इति मन्यते। एवं भवति। स्थाने किं रूपः अस्ति? वध इति। हन् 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 रूपः, हन् रूपः स्थानी खलु? तस्य स्थाने वध इति आदेशः। सः हन् संज्ञकः भवति। इदानीं स्थानी संज्ञकः। स्थानी स्थानी हन् अस्ति, अतः हन् संज्ञकः भवति। इदानीं हनः उच्यमानं कार्यं कस्य भवति? वधस्य। इदानीं हनः स्वस्य भवति वा? हनः स्वस्य भवति वा? स्वस्य इत्युक्ते हन् रूपस्य, यदा हन् रूपस्येव भवति वा कार्यं? न, वध इति आदेशः अस्ति किल। इदानीं पक्षे खलु वधादेशः। आम् आम् आम्। यस्मिन् पक्षे वधादेशः तस्य हन् इति संज्ञा, तदनन्तरं तस्य वध इति संज्ञिनः कार्यं भवति। एवं वा? आम् आम् आम्। वधादेशे कृते आत्मनेपदं भवति, वधादेशाभावे उदाहरणम् आहत इति रूपं तत्र। वधादेशाभावे अत्र आहत इति रूपम् इष्यते। कथं भवति इदम्? आङ्पूर्वकस्य हन धातोः लुङ्लकारः आङ्गो यमानः इति आत्मनेपदं प्राप्तं। हन धातोः लकारस्य स्थाने आत्मनेपदे ष्वन्यत्रस्यामिति वावधादेशः न भवति, पक्षे न भवति इति ज्ञामहे। अतः आङ् हन् सिच् त इति स्थितिः। एवमस्ति वा? आ हन् सिच् त वधादेशः न जातः। तदनन्तरं हनः सिच् इति एकं सूत्रं वर्तते। हनः सिच् इति एकं सूत्रं वर्तते। किं करोति? आत्मनेपदे परतः हनः उत्तरस्य सिच् इत्यस्य कित्वं भवति। हनस्सिच् यमो गन्धने विभाषोपयमने स्थाघोरिच्च इति प्रथमाध्यायस्य द्वितीयपादस्य इदं सूत्रं। तत्र कित्वं विधीयते, सिच् प्रत्ययस्य कित्वं विधीयते। इदानीं सिच् प्रत्ययः कित् अस्ति, तेन नकारस्य लोपो भवति। अनुदात्तोपदेश बनति तनोत्यादीनां हनुनासिकलोपो झलिक्निति इति सूत्रेण नकारस्य लोपः जातः। आ ह स त इति स्थितिः। ह्रस्वादङ्गादिति सकारस्यापि लोपः। अवगतं वा? आहत इति रूपम्, आहत इति रूपम् एवं सिद्ध्यति। ह्रस्वादङ्गादिति सलोपः, आहत इति रूपम्। अत्र किम् इष्यते? आत्मनेपदम् इष्यते सर्वत्र। आङ्गो यमहनः इति। परन्तु हन् इति इदानीं कस्य संज्ञा अस्ति? वध इत्यस्य संज्ञा अस्ति खलु? अयं स्थानी, तस्य स्थाने आदेशः वध, सः वधादेशः किं भवति? स्थानी इति संज्ञां लभते। स्थानी हन् रूपः आसीत्, स एव अस्यापि संज्ञा। अस्ति वा एवम्? इदानीं हनः उच्यमानं कार्यं कस्य भवति? वध इत्यस्य भवति। हनः इत्यस्य स्वयं न भवति। एवं वा? अवगतं वा?
हनस्य च न प्रवर्तते। स्वरूपेण तिष्ठति। हन् यदा स्वरूपेण तिष्ठति वधादेशं न प्राप्नोति तदा किं भवति? तस्य हनः विधीयमानं कार्यम् आत्मनेपदं स्वरूपे तिष्ठतः हन् रूपस्य न भवति आत्मनेपदम्। यतः संज्ञा संज्ञिनं प्रत्याय स्वयं निवर्तते, स्वयं कार्यं न प्राप्नोति खलु। आम् आम्, गुणः वृद्धिः हन् इति संज्ञा कस्य अस्ति? वध इत्यस्य अस्ति। अतः वधादनन्तरम् आत्मनेपदं विधीयते, स्वयं हनः उत्तरस्य लकारस्य आत्मनेपदं न स्यात्। ट्रांसफर कृतम् इदानीं। ये जो लास्ट मुझे समझ में नहीं आया। आहत जहां जहां भी संज्ञा सूत्र होता है वहां क्या होगा? संज्ञा जो है वो संज्ञी को प्रत्यायन करके स्वयं कुछ कार्य प्राप्त नहीं करता है ना। यथा वृद्धिरादेश, ये संज्ञा संज्ञी सूत्र है ना। आकार एकार औकार इन तीन वर्णों का वृद्धि ये संज्ञा होती है, ये संज्ञा सूत्र है। अब हम गए वहां पर वृद्धिरेचि इस सूत्र में, वृद्धिरेचि इस सूत्र में गए और वहां क्या देखा हमने? जहां पर अवर्ण से उत्तर एच वर्ण परे हो तो पूर्व पर के स्थान में वृद्धि ये आदेश होगा। तो वृद्धि कहने पर क्या होंगे वहां पर? ये जो संज्ञा है अपनी जो संज्ञी वर्ण है आ आई औ, इन तीनों को वहां पर उपस्थापित करके स्वयं वहां पर उपस्थित नहीं होता है। वृद्धि अकार ऋकार धकारों को हम देखते नहीं है वहां पर, केवल आ आई औ इन वर्णों को ही देखेंगे, है ना। ऐसे ही अगर ये जो सूत्र है स्थानीय आदेशः अनल विधौ, इस सूत्र को हम वत्करण नहीं करेंगे, वति प्रत्यय नहीं लगाएंगे, तो ये सूत्र होगा संज्ञा संज्ञी सूत्र। जो आदेश है वो स्थानीय संज्ञक होंगे। स्थानीय संज्ञा का मतलब क्या? स्थानीय जिस रूप से है वह रूप इस आदेश का भी संज्ञा। अब स्थानीय क्या है? हन, ये स्थानीय, इसके स्थान में हुआ आदेश वध। अब ये जो वध है ये स्थानीय संज्ञक होगा। स्थानीय का मतलब हन, ये हन जो है ये संज्ञा होगी इसकी, वध की संज्ञा होगी। तो जहां भी हम हन ये उच्चारण करेंगे तब तब वहां पर किसका प्रत्यायन होगा? ये क्योंकि संज्ञा सूत्र है, हन जो है अपना जो आदेश है जो संज्ञी है वध को उपस्थापित कर देगा। तो वध के बाद आत्मनेपद सिद्ध हो जाएगा, परंतु स्वयं जो हन है उसको आत्मनेपद नहीं होगा, है ना। यहाँ जैसे इष्ट है, यहाँ पर जैसे जब वधादेश नहीं होंगे, जब वधादेश नहीं होगा तब हन हन रूप में ही है। तो यत्र यत्र हन तत्र तत्र वध इति आदेशः इति संज्ञा संज्ञी भावः। यत्र यत्र स्थाने तत्र तत्र क्षम्यतां, यत्र यत्र आदेशः भवति तत्र सर्वत्र स्थानिनः प्रत्यायनं भवति, एवं वा। आदेशः किं भवति? आदेशस्य स्थाने इति संज्ञा भवति। यत्र यत्र स्थाने तत्र आदेशस्य प्रत्यायनं करोति, क्षम्यतां, यत्र यत्र स्थाने तत्र आदेशस्य प्रत्यायनं भवति। अत्र स्थाने किं वर्तते? हन्, सर्वत्र आदेशस्य प्रत्यायनं करोति, स्वस्य कृते किमपि कार्यं न भावयति। यदि सूत्रे अन्यतरस्याम् इति उक्तत्वादपि वध इति आदेशः भवति, आदेशः विकल्पेन भवति आत्मनेपदे। आम् आम्, अत्र नास्ति किल, आहत इत्यत्र तु वध आदेशः नास्ति। अतः तत्र आत्मनेपदेषु इति तदेव उक्तं मया, आत्मनेपदेषु इति विषयसप्तमी, परसप्तमी नास्ति। विवक्षायामेव हनधातोः तदा वध आदेशः भवति। तदा वधादेशो भवति। यदा हन् रूपः भवति तस्य तदा आत्मनेपदमेव न स्यात्, इष्यते आत्मनेपदं। तत् कथं सिद्ध्यति? वत्करणात् सिद्ध्यति। अवगतं वा?
ये आहत रूप सिद्ध नहीं होगा अगर। हाँ, क्योंकि आत्मनेपद नहीं होगा। जहां जहां भी आप हन ये उच्चारण करेंगे तो ये हन जो है ये संज्ञा होगा। हाँ किसकी? आदेश की संज्ञा है ये। हाँ वध इस आदेश का, हन ये संज्ञा। हाँ तो संज्ञा क्या करेगा? हर दम वो अपना संज्ञी को प्रत्यायन करके स्वयं हट जाएगा। हाँ, तो जहां जहां भी वध ये रूप मिलेगा वहां आंगो या यमहनः काम करेगा, आत्मनेपद को विधान करेगा। परंतु जब हन हन रूप में ही है तब आत्मनेपदन नहीं हो पाएगा। परंतु इष्ट तो वहां भी है। आंग पूर्वक यम धातु, हन धातु से आत्मनेपद हम वधादेश के अभाव में भी इष्ट चाहते हैं, परंतु वो नहीं हो पाएगा। अवगतं वा? उदाहरणं पश्यामः। आंगो यमहनः इति वधेः आत्मनेपदं स्यात् न तु हन्तेः। वधादेशस्य आत्मनेपदं भवति, परन्तु हन्तेः आत्मनेपदं न स्यात्। वत्करणे तु सति अतिदेशोऽयं भवति। वत्करण जब करेंगे तब अतिदेश महाना जाएगा, ये संज्ञा सूत्र नहीं। तदा इदं सूत्रं संज्ञा सूत्रं न भवति, अपितु अतिदेश सूत्रं भवति। कदा? वत्करणे कृते। यदि वत्करणं नास्ति तदा संज्ञा सूत्रं, वत्करणम् अस्ति तर्हि इदम् अतिदेश सूत्रम्। अतिदेशेन च अन्यसम्बन्धि कार्यम् अन्यत्र सम्पाद्यते। न तु तत्र स्वाश्रयं निवर्त्यते। अवगतं वा? स्वाश्रयस्य निवृत्तिर्न भवति। स्वयं तु कार्यं प्राप्नोत्येव। उदाहरणं पश्यामः। एकः ब्राह्मणः, एकः क्षत्रियः। इदानीम् अतिदेशः कथम् अस्ति? ब्राह्मणवत् अस्मिन् क्षत्रिये वर्तितव्यम् इति अतिदेशे अस्मिन् क्षत्रिये ब्राह्मणवत् व्यवहारः कर्तव्यः इति अतिदिश्यते। तेन किं भवति? तदा ब्राह्मण संबंधि कार्यं क्षत्रिये भाव्यते। अत्र यत् कार्यमस्ति तत्सर्वम् अत्रापि भवति। तेन एषः अग्रस्थानं लभते, पादाभिवन्दनं लभते, सर्वं लभते। ब्राह्मणस्य या ब्राह्मण संबंधी यः व्यवहारः, सः व्यवहारः क्षत्रिये अपि भवति। एतेन ब्राह्मणे ब्राह्मण व्यवहारः निष्कासितो भवति वा? अतिदेशेन अस्ति वा एवं? ब्राह्मणे अग्रपूजनं सर्वं भवति। अग्रपूजनम्, अग्रस्थानं, पादाभिवन्दनं सर्वम् अत्र ब्राह्मणे भवति। ब्राह्मणः नास्ति, एकस्मिन् कार्यक्रमे ब्राह्मणः न आगतः, तदा ब्राह्मणवत् क्षत्रिये वर्तितव्यं। यदि तस्मिन् कार्यक्रमे तस्यां सदसि अत्र यदि क्षत्रियः वर्तते तर्हि तं क्षत्रियं ब्राह्मणवत् तत्र वर्तितव्यं, ब्राह्मणवत् क्षत्रिये वर्तितव्यम् इत्युक्ते क्षत्रियः किं लभते? ब्राह्मणयोग्यं सर्वं गौरवं क्षत्रियः प्राप्नोति। एवं वा? अतिदेशमस्ति, अतिदिष्टः अयं ब्राह्मणवत् इति कृत्वा ब्राह्मणे यद्यत् पूजनम् अस्ति तत् निष्कासितं भवति वा? इतः परं क्षत्रियेषु ब्राह्मणव्यवहारः कर्तव्यः, ब्राह्मणे ब्राह्मणव्यवहारः नैव कार्यः इति भवति वा? न भवति। ब्राह्मणे ब्राह्मणव्यवहारः भवति। क्षत्रिये अपि ब्राह्मणवत् व्यवहारः कर्तव्यः इत्युक्ते ब्राह्मणे ब्राह्मणव्यवहारः अपसृतः न भवति। एवं वा? अस्ति वा एवं? संज्ञासंज्ञसूत्रे तावत् अयं दोषः भवति। अतिदेशसूत्रे तावत् स्वाश्रयं कार्यं लभते। ब्राह्मणः ब्राह्मणत्वप्रयुक्तं कार्यं गौरवं सर्वं प्राप्नोत्येव। अतिदेशे कृते अपि, क्षत्रिये ब्राह्मणातिदेशे कृते अपि ब्राह्मणः स्वाश्रयं कार्यं प्राप्नोत्येव। एकस्मिन् कार्यक्रमे ब्राह्मणः नागतः, अतः क्षत्रियः
ब्राह्मणतुल्यं कार्यं प्राप्नोति, ब्राह्मणतुल्यं गौरवं सर्वं सम्पादयति। यस्मिन् क्षेत्रे अथवा अन्यस्मिन् कार्यक्रमे यदि ब्राह्मणः अस्ति तर्हि सः ब्राह्मणः ब्राह्मणगतं कार्यं लभते वा, गौरवादिकं प्राप्नोति वा न वा? प्राप्नोति। तत्र नोच्यते खलु, न न न अन्यस्मिन् कार्यक्रमे अस्माभिः एवं दृष्टं, तत्र क्षत्रिये ब्राह्मणवत् व्यवहारः कर्तव्यः इति उक्तम्, अतः ब्राह्मणे ब्राह्मणव्यवहारः नैव करणीयः इति उच्यते वा? नोच्यते खलु। हाँ, एक सभा में ब्राह्मण नहीं थे तो वहां पर क्षत्रिय जो है उनको ब्राह्मणों के जैसे व्यवहार करना है। हाँ, ब्राह्मणों का व्यवहार जो है, अग्रस्थान, पूजा, सभी वो क्षत्रियों को प्राप्त हो गए। तो हमने एक बार देखा कि क्षत्रिय जो है वो ब्राह्मणों के समान कार्य को प्राप्त कर रहे हैं। एक सभा दूसरी जगह पे गए जहां पर ब्राह्मण थे, ब्राह्मण विराजमान थे वहां पर। तो वहां पर कि हमने अन्यत्र एक जगह देखा था कि क्षत्रियों को ब्राह्मणवत समान, ब्राह्मण के समान पूजन, अग्रस्थान आदि प्राप्त हो रहे हैं। एक अतिदेश वाक्य भी देखा हमने कि ब्राह्मणवत क्षत्रिय वर्तितव्यम, तो क्षत्रियों में ब्राह्मणों के जैसा व्यवहार करना है, ये देखा है। तो ब्राह्मणों का व्यवहार कहाँ पर करना है? केवल क्षत्रियों में करना है, ब्राह्मणों में नहीं करना है, ऐसे होता है क्या? ब्राह्मणों का जो पूजन, अग्रस्थान आदि जो भी है वो ब्राह्मणों के अभाव में क्षत्रिय प्राप्त होते हैं। अगर ब्राह्मण है वहां पर तो ब्राह्मण को ही मिलते हैं ना। ब्राह्मण के अभाव में अतिदेश होगा, अगर ब्राह्मण साक्षात है तो वहां ब्राह्मण को ही मिलेगा। हाँ, तो ऐसे ही जब अगर ये स्थानीय आदेश हो जाता तो ये नहीं प्राप्त होता, उधर क्षत्रियों को भी मिलेगा। हाँ, क्षत्रियों को ही मिलने लगेगा, उनको भी लगेगा, क्षत्रियों में ही करना है, ब्राह्मणों में ये होने लग जाएगा स्थानीय आदेश। हाँ, स्थानीय आदेश को हम यदि संज्ञा संज्ञी सूत्र मान लेंगे तो ये होने लगेगा। अवगतं वा? ब्राह्मणवत् क्षत्रिय वर्तितव्यम् इति अतिदेशे तद् ब्राह्मण संबंधि कार्यं यदस्ति तद् क्षत्रिये भाव्यते। एतेन न तु ब्राह्मणस्य यत् स्वाश्रयम् अग्रभोजनादि तत् ब्राह्मणात् व्यावर्त्यते, ब्राह्मणात् व्यावर्त्य क्षत्रिय आरोपणं नास्ति। ब्राह्मणः नासीत् अतः क्षत्रिय ब्राह्मणतुल्यं व्यवहारः। यदि ब्राह्मणः भवति तदा ब्राह्मणे एव ब्राह्मणव्यवहारः, एवं खलु? अगर ये संज्ञा संगी हो गया तो अगर एक सभा में ब्राह्मण क्षत्रिय दोनों उपस्थित हैं, उस सभा में क्षत्रियों को भी ब्राह्मण जैसा नहीं, वो क्या होगा? ब्राह्मण जैसा नहीं, क्षत्रियों को ही मिलेगा। हाँ, वो संज्ञा हो जाएगा क्षत्रियों का, ये ब्राह्मण संज्ञक है। हाँ, क्षत्रियों को नाम मिल गया ब्राह्मण। हाँ, हाँ, तो ब्राह्मण स्वयं होगा तो भी उसको वो नहीं मिलेगा। हाँ, ओके, है ना? क्षत्रियों को हम पुकारने लग गए क्षत्रियों को ब्राह्मण इस संज्ञा से। हाँ, तो उस नाम से, क्योंकि ब्राह्मण इस नाम से क्षत्रियों को पुकार रहे हैं, तो ब्राह्मण संबंधी कार्य सभी क्षत्रियों को ही मिलने लगेगा। क्योंकि हमने आदेश किया हुआ है ना, क्षत्रियों को ब्राह्मण, ये आदेश किया हुआ है, संज्ञा आदेश किया हुआ है। तो ब्राह्मण जो स्वयं ब्राह्मण थे उनको वो ब्राह्मण कार्य नहीं मिलेंगे। अवगतं वा? न तो ब्राह्मण से यत् स्वाश्रयम् अग्रभोजनादि तद् व्यावर्त्यते। अतः स्वाश्रयम् अपि इति अपि शब्दात् अतिदेश प्रापितम् आदेशे पराश्रितम् अपि भवति। अवगतं वा? स्वाश्रयम् अपि यथा स्यात्, स्वाश्रयं तेन स्थान्याश्रयमित् कार्यं तत्तु भवत्येव। एतेन स्वाश्रयम् अपि, तत्र अपि पदं किमर्थं योजयितं? वृत्तिकारः स्वाश्रयम् अपि यथा स्यात्, अपि शब्देन किं कः अभिप्रायः तस्य इति चेत् किम् अभिप्रयति? स्वाश्रयम् इति अपि शब्दात् अतिदेशप्रापितम् आदेशे पराश्रितम् अपि भवति इत्येवम् इति अमुमर्थं द्योतयितुम् अपि शब्दम् अपि योजयति तत्र। अवगतं वा?
ये जो एग्जाम्पल हण और वध वो धातु के एग्जैक्ट सिमिलर एग्जाम्पल ये ब्राह्मण क्षत्रिय का। हाँ, हाँ सही। ये अतिदेश का उदाहरण है। वहां यदि वो हन धातु के स्थान में जो हम आदेश करते हैं वध, उसको हम संज्ञा संज्ञी सूत्र कह दें। हाँ। आदेशः स्थानी अथवा स्थानी आदेशः, स्थानी आदेशः, ऐसे ये संज्ञा संज्ञी सूत्र कर देते हैं तो वहां पर दोष आएगा। हाँ, आदेश होने के बाद जो वध है वही कार्य को प्राप्त करेगा, जो हन जो अपने स्वरूप में है वो प्राप्त ही नहीं हो पाएगा। अपना हन रूप से कोई भी काम आत्मनेपद आदि वो प्राप्त नहीं होंगे स्वरूप में स्थित हन को। आदिष्ट जो हन होगा, वधरूप आदिष्ट जो हन होगा, तो उसको तो काम हो जाएगा, परंतु हन रूप को काम नहीं हो पाएगा। अवगतं वा? ओदलकृत्यानि इतोपि सन्ति वा? तर्हि अत्र सार्धचतुर्वादनं जातम्। अत्र